good afternoon one and all. Today we are going to discuss a new lesson which is going to deal about yes or no questions. So let us begin. Kim am na? Atra pashyantu. Kim eshaha vrukshaha? Atra pashyantu chitramadhe. Am eshaha vrukshaha. Uttara kim asti? Am eshaha vrukshaha. किम एषः अश्वः न एषः अश्वः अस्ति न एषः गजः किम एतत् पुष्पं पश्यन्तु न एतत् आम्रफलम् किम एषा बालिका न एषः बालकः अधुना वस्तूनि दर्शयामि तदनन्तरं भवन्तः सर्वे उत्तरं वदतु किम एषः सुधाखण्डः अत्र आगच्छ किम एषः सुधाखण्डः आम एषः सुधाखण्डः उत्तमम् किम एतत् तैलं पश्यन्तु सर्वे किम एतत् तैलं न एतत् उपनेत्रम् अधुना अनेकं पश्यामः किम एषा अंकणी किम एषा अंकणी पश्यन्तु अत्र आगच्छ वद किम एषा अंकणी न एषा घटी एषा घटी घटी गच्छ किम एतत् भ्रमणध्वनियंत्रम् किम एतत् भ्रमणध्वनियंत्रम् उत्तरम् एतत् भ्रमणध्वनियंत्रम् अत्र आगच्छ वद अत्र आगच्छ किम एतत् भ्रमणध्वनियंत्रम् आम एतत् भ्रमणध्वनियंत्रम् किम एषा लेखनी किम एषा लेखनी न एषा अंकणी सर्वे जानन्ति वा अधुना जस्ट नाउ वी हैव सीन द सिंगुलर वर्ड्स एंड द सिंगुलर ऑब्जेक्ट्स नाउ वी आर गोइंग टू सी डबल ऑब्जेक्ट्स एंड हाउ टू यूज एस और नो इन दैट with the double words. Now everywhere you can see two objects and at the same time we are going to see male, female and neuter gender words in that and how they are used. Let us begin. Kim etau shukau rabbit. Shukau artha rabbit. Kim etau shukau na etau मत्स्यौ किम एतौ घटौ आम एतौ घटौ किम एतौ मयूरौ न एतौ सूर्पौ किम एते माले आम एते माले किम एते पत्रे आम एते पत्रे किम एते छात्रे आम न एते न छत्रे परंतु एते गृहे एते किम एते गृहे अधुना अन्य उदाहरणानि पश्यामः किम एते अंकण्यौ किम एते अंकण्यौ अत्र आगच्छ एते अंकण्यौ न एते अंकण्यौ न एते लेखन्यौ एते लेखन्यौ
एते मापिके किम एते मापिके अत्र आगच्छ वद किम एते मापिके किम एते मापिके एते मापिके किम एतौ किम एतौ सुधाखंडौ आगच्छ किम एतौ सुखा सुधाखंडौ आम एतौ सुधाखंडौ किम एते नार्यौ किम एते नार्यौ अत्र पश्यन्तु भवन्तः सर्वे एषा प्रश्नः भवतां कृते अस्ति किम एतौ नार्यौ न एते मापिके अधुना अत्र सर्वे द्विवचन शब्दाः वयं दृष्टवन्तः लेट अस डिस्कस द प्लूरल फॉर्म ऑफ द वर्ड्स व्हाइल आस्किंग क्वेश्चंस किम आम न किम एते वृक्षाः आम एते वृक्षाः किम एते मयूराः न एते गजाः किम एतानि वस्त्राणि किम एतानि वस्त्राणि न एतानि फलानि एतानि फलानि किम एतानि पर्णानि पश्यन्तु आम एतानि पर्णानि किम एताः नौकाः नौकाः स्त्रीलिंग प्रश्नार्थे अहं पृच्छामि किम एताः नौकाः न एताः लताः क्लाइंबर्स किम एताः सम्मार्जन्यः सम्मार्जनी सम्मार्जन्यौ सम्मार्जन्याः किम एताः सम्मार्जन्यः आम एताः सम्मार्जन्यः अधुना अत्र पश्यन्तु किम एतानि आम्राणि किम एतानि आम्राणि न एतानि पर्णानि किम एतानि पर्णानि न एतानि पुस्तकानि In this way, we have learned singular, plural while asking questions. You can see this column is for male gender, pullinga shabdaha. This column is for neuter gender, napusakalinga shabdaha. This column is for female gender, that is like same female gender words like strilinga shabdaha. नौका नौके नौकाः नौका नौके नौकाः लता लते लता लते लताः सम्मार्जनी सम्मार्जन्यौ सम्मार्जन्यः व्हाइल आई वाज टीचिंग बिफोर दिस लेक्चर आई हैव टोल्ड यू दैट देयर आर टू टाइप्स ऑफ स्त्रीलिंग वर्ड्स लाइक इन दिस टाइम आकारांत ईकारांत आकारांत लता नौका दोला अनेक शब्दा ईकारांत गौरी वेल्लनी पुनःपूरणी अंकणी आकारांत शब्दा हाउ दिस रन दोस वर्ड्स लता लते लताः माला माले मालाः नौका नौके नौकाः ईकारांत शब्द गौरी गौर्यौ गौर्यः नदी नद्यौ नद्यः अंकणी अंकण्यौ अंकण्यः इन दिस वे दिस गो वन मोर थिंग आई वांटेड टू टेल यू दैट व्हाइल रीडिंग दिस किम आम न यू हैव टू कीप इन माइंड दैट इन द मेल फॉर्म वी हैव एषः
एतौ एते फॉर नियर सह तौ ते फॉर फार इन द सेम वे फॉर फीमेल जेंडर फॉर स्त्रीलिंग शब्दः वी हैव एषा एते एताः बहु सा ते ताः बहु इन द सेम वे फॉर न्यूट्रल जेंडर वी हैव तत् ते तानि फॉर फार एतत् एते एतत् एते एतानि फॉर नियर Keep this in mind and solve the exercise which I have given in the PDF.